अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्त ये नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्ता सर्वत्र विजयी भवेद् सर्पदर्शन काले वा पूजा काले च यपठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत् ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि इति श्री नवनागस्तोत्रम्।